हवामहि प्रणं त्वां प्रियवतीं हवामहि निधिनं त्वां निधिपतिं हवामहि वस्वोर्ममः गङ्गणपतये आसन नमः गङ्गणपतये पादासन नमः गङ्गणपतये पाद्योदकं नमः अर्घ्योदकं स्वाहा गन्धीय नमः पुष्पाणि घोषोः वं आवाहनं संस्थापनं संयोधानं सकलकरणं हृदाय नमः शिरसे स्वाहा शिखाय ऊषड्कवचाय हुनेत्राभ्यं ऊषड्करतलकपृष्ठाभ्यं पटंस्त्राय भट अस्य श्री ग्रामदेवती नमः ग्रामदेवती मावैहामि ग्रामदेवती अत्र आगच्छ यः आगच्छ यो तिष्ठन् अत्राधिष्ठानं गुरुतं वरुणस्य अम्बनमसीः वरुणस्योः स्तम्भसर्जनिश्चं वरुणस्य मृतसदन्यासीत् वरुणस्य मृतसदनमासि इति घटे जलपुरं समर्पयामि सुन्दरेवं प्राधेनेषु घनासवातं गृह्यं वृन्दिजुहाकृतसुधारङ्गरुष्णवाचिकाष्टाभिनन्दनभिमानं सुन्दरं समर्पयामि चन्द्रस्य महापुण्यं पवित्रं पावनासनं अपदाहृत नित्यं लक्ष्मी वसन्ति सर्वदा सुष्यते लक्ष्मी स्वप्नाय होरात्रे पार्श्वनक्षत्राणि रूपमुष्टवार्तं विष्णुनिशानं निशानं सर्वलोकं निशानं रक्षणं रक्षणं दैवं नदाटनं जपगण्ठनं तेन मुद्रां महामुद्रां परमीकरणं दशमुद्रां दर्शते विद्यं स्वाहं प्रणाय संपानै संव्यानै समुदानै स्व समानै समूर्तवस्नौ श्रीचण्डबलिन विद्यं स्वाहं ददमान हस्तपुष्पं गृहीत्वा आयुर्देहि जसो देहि श्रियं देहि त्वमेव च पुत्र पौत्रं पपौत्रं च देहि मे गणनायकं गणपतिर्वासराखितं पुष्पाणि भूषण स्थानेश्वरी नमस्तुभ्यं सर्वसौभाग्यदायिनी स्थानकामं प्रदे देवी सदा मङ्गलकारिणी वं भ्रुवस्वं स्थानस्वरदव्ये नमः स्थानस्वरदव्ये मावीहामि स्थानस्वरदव्ये अत्र आगच्छ इह आगच्छ इह तिष्ठमत्राधिष्ठानं कृतं वरुणस्य मे जलानामधिकारक पूजयिष्याम्यहं भक्त्यां सर्वकामार्थं सिद्ध्येतं वरुणायुः तव चरणारविन्दजुगले ध्यान भक्ति पुष्पाञ्जलिं समर्पयामि। ॐ यह मध्ये शतदल कमले रत्नसिंहासनस्थं भद्रायं वामभागे रथचरणयुक्तं मौलिबन्धेन्दुरेखा जामं जम्यं सदा पातु नैऋतं नैऋतं प्रभु नमस्कारं पूज्याः उवां प्रणाभिः हृतं त्रयं क्रम्भुकं कुसुमानित्यु तिलकं पुष्पाणि तुलसीदल।